नमस्कारः। अद्य भारतसर्वकारेण प्रायोजितायां ई-स्नातकोत्तरपाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पाठः वर्तते स वर्तते 39 पाठः। उदयमानानि, लङ्कोदयमानानि वा निरक्षोदयमानानि। तदनन्तरं यत् खलु पत्रं वर्तते तद्वर्तते षोडशपत्रम्, अर्थात् ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। अयि भो मित्राणि, यथा वयं जानीमः यत् कस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति, अर्थात् उद्देश्यं विहाय कस्यापि पाठस्य परिपूर्तिः न भवति वा तत्र पाठे रुचिः एव न भविष्यति। तर्हि अस्य पाठस्यापि कानिचित् उद्देश्यानि पाठस्यास्य अध्ययनात् पूर्वं प्रतिपादितानि सन्ति। कानि च सन्ति उद्देश्यानि? पश्यन्तु तावत्। यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते ज्योतिषशास्त्रीयम् उदयमानानि विषयकं तत्त्वज्ञानं भविष्यति। अर्थात् यः खलु पाठः पठिष्यति स तु ज्योतिषशास्त्रीयम् उदयमानानि, अर्थात् ज्योतिषशास्त्रे वा सिद्धान्तस्कन्धे राशीणां यानि मानानि पठितानि सन्ति वा निरक्षोदयमानानि पठितानि सन्ति तेषामपि ग्रन्थिभेदने दक्षः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते उदयमानविषये लेखनस्य दक्षता आगमिष्यति। अर्थात् चेत् उदयमानविषये किञ्चित् लेखनस्य इच्छा वर्तते, विचिकित्सा वर्तते, तर्हि स तु तस्मिन्नपि विषये पारङ्गतो भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते उदयमानानि अवगमने साफल्यं प्राप्स्यति। अर्थात् कस्य राशेः किं मानं वर्तते, अर्थात् चेत् मेष इत्यस्य इच्छा वर्तते, अर्थात् इत्यस्य किं मानं वर्तते तस्यापि प्रतिपादने दक्षः भविष्यति। अनेनैव प्रकारेण मेषादारभ्य मीनान्तं राशीणाम् उदयमानानि प्रतिपादने दक्षः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते, अर्थात् ज्योतिषशास्त्रे उदयमानानां भूमिकावगमने सहायता भविष्यति। अयि भो मित्राणि, यथा वयं जानीमः यत् लग्नानयने उदयमानानाम् उपयोगिता सार्वत्रिको भवति। अर्थात् उदयमानानि विहाय तस्य संसाधनं वा लग्नस्य संसाधनं नैव भवितुमर्हति। अतः उदयमानानां का वर्तते भूमिका तस्यापि प्रतिपादने वा तस्यावगमने दक्षः भविष्यति। तदनन्तरम् उदयमानस्य सम्यक् बोधः करिष्यति। अर्थात् उदयमानानां किं स्वरूपं भवति, तत्र क्षेत्रे कीदृशी स्थितिः वर्तते उदयमानानाम्, एतस्यापि प्रतिपादने दक्षः भविष्यति। तदनन्तरम् अत्र पाठस्यास्य परिचयः मया अत्र समुपस्थाप्यते। यथा वयं जानीमः यत् वेदस्य नेत्राङ्गरूपं ज्योतिषशास्त्रं लोकोपकारकं प्रत्यक्षशास्त्रं वर्तते। अर्थात् ज्योतिषशास्त्रं वेदांगे वर्तते वा वेदपुरुषस्य नेतृत्वेन तिष्ठति। तत्र ज्योतिः पिण्डानां विषये अध्ययनत्वात् अस्य नाम ज्योतिषशास्त्रम् उचितमेव वर्तते। ज्योतिष्काः ग्रहाः नक्षत्राणि च ज्योतिषशास्त्रस्य अध्ययनस्य मूलभूते अंगे स्तः। ग्रहाः सञ्चरणशीलाः, नक्षत्राणि च स्थिराणि भवन्ति। तत्र नक्षत्रपदेन किम् अवबुध्यते? नक्षरतीति नक्षत्रम्। अर्थात् येषु पिण्डेषु स्वगतित्वं नास्ति, अर्थात् ये गतिविहीनानि पिण्डानि सन्ति तेषां ज्योतिषशास्त्रे नक्षत्रसंज्ञा कृता वर्तते। एवञ्च ये गमनशीलाः सन्ति, अर्थात् येषु पिण्डेषु स्वगतित्वं वर्तते ते तु ग्रहपदेन वा ग्रहपदवाचकाः सन्ति। तौ ग्रहाः नक्षत्राणि च गगने एकस्मिन् दिने तत्र भांसात्मके वृत्ते भवतः। तस्मिन् वृत्ते 27 नक्षत्राणां स्थानानि सन्ति।
अर्थात भांसात्मकस्य वृत्तमंडलस्य सप्तविंशतिदा विभागेन एकैक विभागे प्रत्येकं नक्षत्रं भवति। तेनानुसारेण चेत् 3 षट् 0 इदं चेत् सप्तविंशति इत्यनेन विभाजिते तदा 13 अंशः 20 कला मानस्य एकं नक्षत्रं समायाति। तथा च अस्मिन्नेव क्रांतिवृत्तस्य राश्यानुसारेण 12 भागाः कल्पिताः सन्ति प्राक्तनैः आचार्यैः वा। अर्थात चेत् 3 षट् 0 इदं 12 तदा 30 अंशात्मके भागे एक राशेः मानं भवति। ते सन्ति मेषः, वृषः, मिथुनं, करकः, सिंहः, कन्या, तुला, वृश्चिकः, धनुः, मकरः, कुम्भः, मीनश्च 12 राशयः भवन्ति। यथोक्तमपि वर्तते मेषो वृषोऽथ मिथुनं कर्कटः सिंह कन्यके तुलाथ वृश्चिकयो धन्वी मकर कुम्भ मीनकौ। अनेन प्रकारेण राशीनां प्रतिपादनं वर्तते। वस्तुतः क्रांतिमण्डलस्यैव 12 भागाः राशिपदवाचकाः भवन्ति। तस्मिन् क्रांतिवृत्ते ग्रहाः भ्रमन्ति। ग्रहाः स्वस्वगत्या भ्रमन् सन् चेत् 30 अंशस्य भोगं कुर्वन्ति तदा तस्य राशिः संज्ञा इति भवति। तदनन्तरं स्वस्वविमण्डले के ग्रहाः भवन्ति तदा सूर्यः, चन्द्रः, बृहस्पतिः, शुक्रः, शनिः, राहुः, केतुश्चैते नवग्रहाः। तथा अनेनैव प्रकारेण 27 कानिचन नक्षत्राणि सन्ति तेषामपि मया प्रतिपादनं क्रियते। अर्थात् अश्विनी, तदनन्तरं भरणी, तदनन्तरं कृत्तिका, तदनन्तरं रोहिणी, तदनन्तरं मृगशिरः, ततः आद्रा, ततः पुनर्वसु, ततः पुष्यः, ततः आश्लेषा, ततः मघा, ततः पूर्वा फाल्गुनी, ततः उत्तरा फाल्गुनी, ततः हस्तः, चित्रा, स्वाति, विशाखा, अनुराधा, ज्येष्ठा, मूलं, पूर्वाषाढ़ा, उत्तराषाढ़ा, श्रवण, घनिष्ठा, शतभिषः, पूर्वा भाद्रपद, उत्तरा भाद्रपद, रेवती च 27 नक्षत्राणि भवन्ति इति। वस्तुतः यथोक्तमपि वर्तते अश्विनी भरणी चैव कृत्तिका रोहिणी तथा मृगशीर्ष तथा आद्रा पुनर्वसुरतः परम पुष्यश्लेषा मघा प्रोक्ता पूर्वा चोत्तर फाल्गुनी हस्तश्चित्रा तथा स्वाति विशाखा तदनन्तरम् अनुराधा तथा ज्येष्ठा मूलभं च ततः परम् इत्यनेन प्रकारेण 27 नक्षत्राणां चर्चा ज्योतिषशास्त्रे प्रतिपादितं वर्तते। एतेषां राशि ग्रह नक्षत्राणां स्थितिज्ञानार्थम् अत्र क्रांतिवृत्तं मया प्रस्तूयते। पश्यन्तु तावत् चित्रमिदम्। अत्र ध्रुवस्थानं वर्तते। ध्रुवस्थानात् तत्र ध्रुवस्थानात् चतुर्विंशत्यंश अंतरे तत्र कदम्बतारा भ्रमति। ततः ध्रुवस्थानात् 90 नाडीवृत्तस्य निर्माणं भवति। एवञ्च कदम्बस्थानात् अर्थात यत्र कदम्बतारा भवति तस्मादेव स्थानात् तत्र 90 क्रांतिवृत्तस्य निर्माणं भवति। वस्तुतः यथोक्तमपि वर्तते यत् ध्रुवस्थानात् 90 नाडीवृत्तं तदुच्यते। अनेनैव प्रकारेण अस्मिन् क्रांतिवृत्ते नवग्रहाणां भ्रमणः स्वस्वतीव्रमन्दगत्या वा भवति। यथा वयं जानीमः यत् सर्वे ग्रहाः समानयोजनात्मकेन मानेन स्वस्वकक्षायां भ्रमन्ति इति। परञ्च तत्र ग्रहाणां स्थितिवशात् अर्थात् क्षेत्रवशाच्च यस्य ग्रहस्य कक्षा दीर्घतमा वर्तते स तु अधिकं कालं गृह्णाति, यस्य कक्षा अल्पतमा वर्तते वा अल्पीयसी वर्तते स तु न्यूनेव काले तस्य भोगं करोति इति। अस्मिन् राशिमानखण्डे यो ग्रहः भवति तस्मिन्नेव राशि ग्रहस्य स्थितिं वयं कथ्यन्ते। क्षितिजे क्रांतिवृत्तस्य यस्मिन् भागः लगति तस्य भागस्य उदयसंज्ञा वा भवति। अत्र उदयमानानां विषये अत्र वयम् अध्ययनं करिष्यामः। तत्र किं नाम उदयमानं? वस्तुतः आकाशे ग्रहनक्षत्रादीनां मापकं स्थानं क्रांतिवृत्तम् एव अस्ति। अर्थात्
ग्रहाणाम आनयनं व दर्शनं क्रांतिवृत्ते अस्माभिः क्रियते वा ग्रहाः क्रांतिवृत्तेव आनीयते अस्माभिः। तत्र षष्ट्युत्तरशतत्रयम् अंशात्मके क्रांतिवृत्ते 27 नक्षत्राणां 12 राशीणां च व्यवस्था वर्तते। तेन माध्यमेन आकाशीय स्थितीनां प्रभावित क्षेत्राणां च विषयज्ञानं कर्तुं शक्यते। एवमत्र कस्यापि राशेः क्रांतिवृत्तस्य खण्डस्य वा उदये जाते यत् समयमानं लगति तदेव मानम् इत्युच्यते। अर्थात् भांसात्मके क्रांतिवृत्तस्य विभागाः यावता अस्वात्मकेन कालेन लंका क्षितिजे समुद्गच्छन्ति ते तेषां राशीणाम् उदयासवः वा उदयमानानि कथ्यन्ते इति तु सूर्यसिद्धान्ते मरीचिकारेण उक्तमपि वर्तते। यद्यपि समेषां 12 राशीणाम् अंशात्मकं समानमानमेव अस्ति तथापि क्षितिजोदयमानं भिन्नं भिन्नं प्रतिपादितं वर्तते। कथं पश्यन्तु तावत् कालज्ञापकं नाड़ीमण्डलं लङ्काक्षितिजे लम्बायमानं वर्तते। अर्थात् नाड़ीवृत्तं लङ्काक्षितिजे लम्बत्वेन तिष्ठति। अतः तदा तेन तत्र सर्वेषां 12 राशीनां कलात्मकमानमपि समानमेव भवितुमर्हति। परञ्च मेषादीनां राश्यादि परिमाणपरिचायकस्य क्रान्तिवृत्तस्य क्षितिजे तिरश्चीनत्वात् तद्विभागानां कलात्मकभोगाः भिन्नाः भिन्नाः एव सन्ति। गोलीयदृष्ट्या क्रांतिवृत्तस्थरास्यादि रास्यन्तबिन्दौ उपरिगत ध्रुवप्रोतवृत्तयोः अन्तरं नाड़ीवृत्ते रास्युदयासु मानं भवति इति तु स्पष्टमेव वर्तते। तत्र भिन्न भिन्न राश्योदयमान प्रसंगे भास्कराचार्येण स्वकीये ग्रन्थे सिद्धांत शिरोमणौ उक्तं वर्तते। किमुक्तं वर्तते पश्यन्तु तावत्। यो हि प्रदेशोपमण्डलस्य तिर्यक् स्थितो यात्युदयं तथास्तं सोल्पेन कालेन य ऊर्ध्वसंस्थो नल्पेन सोऽस्मादुदयान् तुल्याः। य उद्गमे याम्यनता मृगाद्याः स्वस्वापमेनापि निरक्षदेशे याम्यक्षतस्तेति न तत्त्वमाप्ता उद्यन्ति कालेन ततोल्पकेन। अर्थात चेद अस्य शब्दार्थः क्रियते तथा यो हि अर्थात निश्चयेन यः प्रदेशो अपममण्डलस्य अर्थात अपममण्डलस्य प्रदेशः तिर्यक् स्थितो अर्थात तिर्यक् रूपेण संस्थितोऽस्ति। यात्युदयम् अर्थात उदयं याति गच्छति इत्यर्थः। तथास्तं अर्थात तथैव एव अस्तं भवति। सोल्पेन कालेन अर्थात स अल्पसमयेन। य इत्युक्ते यः ऊर्ध्वसंस्थो अनल्पेन अर्थात ऊर्ध्वभागे संस्थितः स तस्मात् दीर्घकालेन सोऽस्मादुदया अर्थात अस्मादेव कारणात् उदयं न तुल्य अर्थात तुल्यं न भवति। किन्तु य इत्युक्ते यः उद्गमे इत्युक्ते उद्भवे याम्यनता अर्थात दक्षिणनतोस्ति मृगाद्या इत्युक्ते मकरादयः स्वस्वापमेनापि अर्थात स्वकीयेन स्थानान्तरितेनापि निरक्षदेशे अर्थात अक्षांशरहिते शून्याक्षदेशे याम्याक्षतस्तेति न तत्त्वमाप्ता अर्थात दक्षिणाक्षतः ते अतिनतत्त्वम् आप्नुवन्ति तदनन्तरम् उद्यन्ति अर्थात उदयं प्राप्नुवन्ति कालेन समेन ततो अल्पकेन अर्थात ततश्च अल्पसमयेन एव। चेद श्लोकस्य व्याख्या अस्माभिः क्रियते तदा किं भविष्यति स्वरूपम्। अर्थात यः प्रदेशः अपममण्डलस्य तिर्यक् भागे संस्थितो भवति तस्मिन् प्रदेशे अल्पकालेन एव सूर्योदयः भवति इति। तथैव अल्पेन समयेन अस्तमपि भवति। तथा च यः प्रदेशः ऊर्ध्वसंस्थितो भवति तस्मिन् प्रदेशे उदयकालः समो न भवति अर्थात तत्र दीर्घकालेन उदयो भवति। निरक्षदेशे मकरादयः राशयः दक्षिणनतत्वात् अल्पसमयेन एव उदयं यान्ति। रास्युदयासूनां निरक्षे साधनं क्रियते। पाठस्यास्य अध्ययनात् पूर्वं कानिचित् पारिभाषिक पदानि सन्ति येषां ज्ञानम् अस्माभिः अवश्यमेव कर्तव्यम्। यत् खलु प्रथमं पदं वर्तते
तद्वर्तते नाड़ीवृत्तम, अर्थात ध्रुवस्थानात् नवत्यंशैः विहितं वृत्तं वर्तते तदेव नाड़ीवृत्तम। नाड़ीवृत्तं तु निरक्षदेशे लम्बत्वेन तिष्ठति, एवंच समेषां जनानां नाड़ीवृत्तं तु समानमेव भवति। एवंच नाड़ीवृत्तस्थ धरातल देशाः अर्थात नाड़ीवृत्ते व नाड़ीवृत्ताधो ये देशाः सन्ति तेषां निरक्षदेशाः संज्ञा इति क्रियते। कथं? तत्र अक्षांशाभावात्, अर्थात अक्षांशस्य प्रवृत्तिः नाड़ीवृत्तादेव भवति। अर्थात नाड़ीवृत्ते शून्य अक्षांश, तदनन्तरं चेत् उत्तरदिशि कोऽपि गच्छति वा दक्षिणदिशि कोऽपि गच्छति तदा अक्षांशस्य वृद्धिः वा ह्रासो वा भवति इति। अनेनैव प्रकारेण तत्र अपरं यत् खलु पदं वर्तते तद् वर्तते क्रांतिवृत्तम्। यथा वयं जानीमः यत् सूर्यः क्रांतिवृत्तं न जहाति, अर्थात क्रांतिवृत्ते एव सूर्यस्य भ्रमणं संजायते वा इत्थमपि वक्तुं शक्नुमः, अर्थात यस्मिन् मार्गे सूर्यः भ्रमति तदेव क्रांतिवृत्तम् इति संज्ञा क्रियते। वस्तुतः सूर्यः एव प्रत्यक्ष दैवत्वेन तिष्ठति अस्मिन् ब्रह्माण्डे। अतः समेषां ग्रहाणाम् आनयनं साधनं वा क्रांतिवृत्तानुरोधेन अस्माभिः क्रियते, अर्थात ये क्रांतिवृत्त समीपस्थाः ग्रहाः सन्ति तेषां संसाधने सारल्यं भवति। अतः क्रांतिवृत्तस्य कल्पना वा साधनं वा प्रतिपादनं ज्योतिषशास्त्रे कृतमस्ति। तदनन्तरं यत् खलु अपरं पदं वर्तते तद् वर्तते राशिः। वस्तुतः क्रांतिवृत्तस्य वा इत्थमपि वक्तुं शक्नुमः, अर्थात राश्यादि परिमाणपरिचायकस्य क्रांतिवृत्तस्य समाद्वादश भागाः राशिपदेन अभिताः भवन्ति। अर्थात यह खलु प्रथमः भागः वर्तते स वर्तते मेषराशिः, तदनन्तरं वृषः, तदनन्तरं मिथुनं, तदनन्तरं कर्कटः, सिंहः, कन्या, तुला, वृश्चिक, धनु, मकर, कुम्भमीनादयः राशयः प्रतिपादिताः सन्ति। अतः अनेनैवानुरोधेन अर्थात पारिभाषिक पदानाम् अनुरोधेन अत्र पाठस्य प्रतिपादनं मया क्रियते। तत्र निरक्षोदयासु संसाधनार्थं व लंकोदयासु साधनार्थं सूर्य सिद्धान्ते ये श्लोकाः सन्ति तेषां प्रतिपादनमपि अत्र मया क्रियते। त्रिभद्युकरणार्धगुणा स्वाहोरात्रार्धभाजिताः क्रमादेकद्वित्रिभज्या तच्चापानि पृथक् पृथक् स्वाधोधः परिशोध्योऽथ मेषालंकोदयासोः। अस्यार्थः क्रियते मया अत्र। अर्थात त्रिभद्युकरणार्धगुणः अर्थात त्रिराशि द्विज्या गुण्याः, स्वाहोरात्रार्धभाजिताः अर्थात स्वक्रांतिज्या संबंधी द्विज्याभिर्भाज्याः, क्रमादेकद्वित्रिभज्याः अर्थात क्रमेण एक राशिज्या, द्विराशिज्या, त्रिराशिज्यायाः, तच्चापानि अर्थात तत्फलानां धनुषि पृथक पृथक अर्थात भिन्न भिन्न स्थाने स्थाप्यानि, स्वाधोधः अर्थात तदनन्तरं स्वाधोधः, परिशोध्योथ अर्थात परिशोध्य मेषालंकोदयासव अर्थात क्रमेण मेषादितः लंकोदयासव भवन्ति, निरक्षोदयासव वा भवन्ति इति स्पष्टमेव वर्तते। तदनन्तरं वर्तते यत् चेद अस्य व्याख्या अस्माभिः क्रियते। अर्थात एकराशिज्या, द्विराशिज्या, त्रिराशिज्यायाः त्रिराशि द्विज्या गुण्याः क्रमात् स्वक्रांतिज्या अर्थात स्वक्रांतिज्या संबंधित द्विज्याभिर्भाज्याः फलानां धनुषि अर्थात भिन्न भिन्न स्थाने स्थाप्यानि, अर्थात स्थानद्वये स्थापनीय। तदनन्तरं स्वाधोध अर्थात एक राशिज्या फलं यथास्थितं ततः प्रथम फलं द्वितीय फलात् द्वितीय फलं तृतीय फलात् ऊनीकृत्य पृथगनुक्तौ प्रथम फलं द्वितीय फलात् न्यूनं कृतं सद्वयोः फलयोः मार्जनात् तृतीये शोध्यासंभवः। प्रथमस्य ज्ञानसंभवश्चेति प्रथम द्वितीय तृतीययोः पृथक् स्थापनम् आवश्यकम्। मेषमारभ्य राशित्रयाणां लंकोदयासवो निरक्षोदयासवो वा भवति इति चेत् लंकोदयासवः इत्यस्य उपपत्तिः प्रसंगे यदा विचार्यते केन प्रकारेण अस्योपपत्तिर्भवति वा लंकोदय साधनस्य मूले किं वर्तते,
अर्थात अस्य कीदृशं भवति आकाशीय स्वरूपम वा केन प्रकारेण अस्य सूत्रस्य निर्वचनम अस्माकम् आचार्यैः कृतं प्राचीनकाले। तदनन्तरं वक्ष्यते मया यत् क्रांतिवृत्त नाड़ीवृत्त संपातात् क्रांतिवृत्ते मेषादि चापांशाः करणः भवति। तत्र गत ध्रुवप्रोते क्रांत्यंशाः भुजः। नाड़ीवृत्ते संपातात् ध्रुवप्रोतावधि विश्वांशाः कोटि इति चापजाते संपातकोणस्य परक्रांति समयस्य ज्ञानात् चापीय त्रिकोणमिति गणितानुसारेण अत्र अस्य संसाधनं क्रियते। अर्थात अत्र भुजज्या चेत् परमाल्पद्विज्या संगुण्य द्विज्या इत्यनेन विभाजिते तदा विश्वांसज्या भवति। ततः सर्वेषां चापानि नाड़ीक्रांतिवृत्त संपातादगतानि शुद्धरास्युदयासु ज्ञानार्थम अधोधः परिशोधितानि। पूर्वोक्तं शौरम क्रांत्यानयनम इह च लंकोदयानयनम एव सम्प्रति प्रसिद्धचापीय त्रिकोणमिति प्रकाराणां मूलमिति भृशं विचिन्त्य बुद्धिमद्भिः। तदनन्तरं किं भवति यत् अत्र स्पष्टीक्रियते मया अस्य विषयस्य क्षेत्रेऽस्मिन्। पश्यन्तु तावत् क्षेत्रमिदम्। अत्र स द फ र य यानि स्थानानि सन्ति तेषामपि परिचयः मया अत्र दीयते। अत्र स वा इत्युक्ते स्वरविशिष्ट स इत्युक्ते संपात स्थाने। ततः स य स्वरविशिष्ट स अत्र नाड़ीवृत्तत्वेन तिष्ठति। तदनन्तरं स र श इति तु क्रांतिवृत्तं वर्तते। तदनन्तरं यत् खलु स्थानं वर्तते ध्रुव, अर्थात ध्रुव इत्युक्ते ध्रुव स्थानं वस्तुतः ज्योतिषशास्त्रे सामान्येन व्यवह्रियते यत् ध्रुवपदेन ध्रुवस्थानमेव बोध्यते छात्रैः। तदनन्तरं वर्तते सन अर्थात नाड़ीवृत्ते विश्वांशाः। तदनन्तरं वर्तते सत अर्थात क्रांतिवृत्ते भुजांशाः। तदनन्तरं वर्तते नत अर्थात ध्रुवप्रोतवृत्ते क्रांत्यंशाः। तत्र प्रोत नाम किम अर्थात कस्मिन्नपि बिन्दोपरि कस्मादपि स्थानात् चेद् सूत्रं वा वृत्तं क्रियते तत्तु प्रोत इत्युच्यते। अर्थात ध्रुवस्थानात् कृतं चापं ध्रुवप्रोतं, क्रांति तत्र कदम्बस्थानात् कृतं चापं कस्मिन्नपि ग्रहोपरि वा कस्मिन्नपि स्थानोपरि तत्तु कदम्बप्रोतमिति भवति। तदनन्तरम् एकराशिज्या द्विराशिज्या त्रिराशिज्या च पृथक पृथक परमाल्पद्विज्या गुणिता स्वास्वहोरात्र वृत्तव्यासार्धेन अर्थात स्वस्वद्विज्या भक्ता एवं पृथक पृथक तेषां त्रयाणामपि फलानां यानि चापानि तानि अधोधः निष्कास्य शेषाणि मेषादितः क्रमेण लंकोदयमानानि भवन्ति। तेषामपि असवात्मकं साधनं क्रियते। एवमत्र निरक्षदेशे सर्वत्र क्षितिजस्य ध्रुवप्रोतवृत्तत्वाद् अतुल्यान्नपि मेषादि राश्युदयमानान्येकरूपाणि भवन्ति। अन्यत्र साक्ष्यदेशे अक्षांशानां भेदात् न्यूनाधिकानि जायन्ते। एवं निरक्षदेशे तु मेषादि रास्यन्तबिन्दुषु पूर्वक्षितिये तत्तद्बिन्दुगत ध्रुवप्रोतवृत्तस्यैव तत्काले क्षितिजवृत्तत्वात् मेषादि राशीणां विश्वांसानामपि तत्र विश्वांसमानानि एव तेषाम् उदयमानानि भवन्ति। किं भवति? एवमेवात्र वृषान्तबिन्दुविश्वांसेभ्यः मेषान्तबिन्दुविश्वांस विशोधनेन अवशिष्टं वृषराशेः निरक्षोदयमानं भवति। एवमेव मिथुनान्तबिन्दु विश्वांसेभ्यः वृषान्तबिन्दुविश्वांस विशोधनेन अवशिष्टं मिथुनराशेः निरक्षोदयमानं सिद्ध्यति। अतोत्र मेषोदयमानात् वृषराश्योदयमानात् मानम् अधिकं जायते एवंच वृषराशोदयमानात् मिथुनस्योदयमानम् अधिकं भवति। साधनावसरेऽस्मिन् मेषादितः मिथुनान्तं यावत् ध्रुवप्रोतवृत्तानि विशोध्यानि विधेयानि भवन्ति। ततः चापीय त्रिकोणमित्यनुपातेन मानानि सोदाहरणानि साध्यन्ते। तत्र यदि मेषान्तद्विज्याकरणे परमाल्पद्विज्याकोटिः तदा मेषज्या चापकरणे किमिति अत्रानुपातेन
चेत् परमाल्पद्विज्या चेत् एक राशि इत्यनेन ज्या गुण्यते एवञ्च मेषान्तद्विज्या भाजिते सति तदा किं फलं भवति यत् 3 3 षट् षट् तत्र मेषोदयासु ज्या किं भवति यत् 1 7 1 9 गुणित 3 1 4 0 इत्यनेन प्रकारेण चेत् एतस्य चापमस्माभिः क्रियते वा अनेन प्रकारेण किं भवति यत् स्वरूपं 1 षट् 0 4 तदनन्तरम् एतस्य चापं यदि अस्माभिः क्रियते तदा 1 षट् 7 0 इत्यनेन प्रकारेण मेषस्य मानं समायाति। तदनन्तरं पुनरनुपासः क्रियते यदि वृषान्तद्विज्यायां परमाल्पद्विज्या तदा द्विराशिज्यायां किमिति तदनन्तरं समायाति वृषराशेः मानं। तदनन्तरं यत् खलु मानं वर्तते तद्भवति यत् 3 4 षट् 8 एवमत्र मेषोदयासु विशोधिते सति फलं भवति 1 7 9 8 एवमत्र सिद्धान्तग्रन्थे स्वल्पान्तरात्वात् पठितमस्ति। यदि पुनः परमाल्पद्विज्यायां परमाल्पद्विज्या तदा त्रिज्या किमिति तदा नाडीवृत्ते त्रिज्या तुल्या राशित्रयोदयासु ज्या भवति इति स्पष्टमेव तस्य मानं समायाति 3 1 4 0 चेत् अस्य चापम् अस्माभिः क्रियते 5 4 0 0 तत्र राशित्रयोदयासवः तत्र राशिद्वयोदय माने शोधिते सति अवशिष्टं भवति 1 9 3 5 इति तु मिथुनोदयासु मानं सिद्ध्यति यथोक्तमपि वर्तते सूर्यसिद्धान्ते खखाष्टयोर्थ गोगैका सरस्त्र्यङ्क हिमांशवः। अत्र त्रयाणां मेषवृषमिथुना राशीनां निरक्षोदयासवः सिद्ध्यन्ति। तत्र नाड़ीक्रांतिवृत्ते सम्पातस्थानात् त्रिभान्तरे तयोः परमान्तरम् अतो मिथुनान्ते धनुरन्ते च क्रांतिः परमा भवति। तत्र उभयत्र क्रान्तेः तुल्यमेव अपचयो भवति। तेन मिथुनसमः करकः वृषसमः सिंहः मेषसमः कन्येति मेषादयः एव व्यस्ता कर्कादयस्त्रयो भवन्ति। तद्यथा मेषस्य मीनस्य च 1 षट् 7 0 असवः वृषस्य कुम्भस्य च 1 7 9 5 असवः मिथुनस्य मकरस्य च 1 9 3 5 अस्वः करकस्य धनोश्च 1 9 3 5 अस्वः सिंहस्य वृश्चिकस्य च 1 7 9 5 अस्वः कन्यायाः तुलायाश्च 1 षट् 7 अशवः भवन्ति इति तु अस्पष्टमेव वर्तते। तदनन्तरं स्पष्टार्थं पश्यन्तु सारिणीम् इदं। तदनन्तरं श्लोकोऽपि वर्तते यत् व्यस्ताव्यस्तेर्युता स्वै स्वै कर्कटाद्यास्ततस्त्रयः उत्क्रमेण षडेवैते भवन्तिष्ठतुलादयः। अनेन प्रकारेण चेत् अस्य व्याख्या क्रियते श्लोकस्यास्य तदा कर्कादि राशित्रयम् अर्थात् कर्कसिंहकन्यानाम् असवः मेषादि राशित्रयाणां व्युत्क्रमेण भवन्ति। यथा मेषस्य वृषस्य मिथुनस्य कर्कस्य इति तु मया पूर्वमेव प्रतिपादितं वर्तते यत् कीदृशं स्वरूपं भवति यत् क्रमेण वा उत्क्रमेण चेत् क्रियते। पश्यन्तु तावत् स्फुटीकरणार्थं यथा मेषस्य किं भवति वृषस्य किं भवति मिथुनस्य किं भवति तदेव पुनः तुलादि षड्राशीनाम् अधाक्रमेण असवः भवन्ति। यथा तुलायाः 1 षट् 7 0 तत्र वृश्चिकराशेः 1 7 9 5 धनोः 1 9 3 5 मकरस्य 1 9 3 5 कुम्भस्य 1 7 9 5 मीनस्य 1 षट् 7 0 इति। अस्य कृतेपि श्लोकः वर्तते अर्थात निरक्षदेशे क्षितिजाख्यवृत्तम् उन्मण्डलं तज्जगुरन्यदेशे स्वेशे कुजेर्कस्य समुद्गमोऽस्मात् चरार्धमर्को दययोस्तु मध्ये। अर्थात अस्य व्याख्या अस्माभिः क्रियते तदा किं भवति निरक्षदेशेषु चराभावात् समेषां 12 राशीणां स्वस्वकालेन उदयः जायन्ते। अन्यत्र तु स्वक्षितिज उन्मण्डलान्तर रूप चरखंडकालेन राश्युदयासवो अंतरिताः भवन्ति यथोक्तं भास्करेण स्वकीय सिद्धांत ग्रंथे। तदनन्तरं सोदय साधनार्थं चरादीनां संस्कारः क्रियते वा चरासवः साध्यन्ते। तत्र स्वक्षितिज उन्मण्डलान्तर रूप चर संस्कारेण निरक्षदेशीयाः उदयासवः स्वदेशीयाः क्रियन्ते। तत्र मेषादि राशित्रयस्य प्रथमः स्वदेशे समुद्गच्छन्ति पश्चात् निरक्षदेशीयाः भवन्ति। अतोत्र चरखण्डकालेन निरक्षोदयासवो हीनाः स्वदेशे उदयासवः सिद्ध्यन्ति।
एवमेव वर्णनं भास्करेण प्रतिपादितं वर्तते। तदनन्तरं पश्यन्तु तावत् किं भवति। अस्मिन् पाठे प्रतिपादित यानि लङ्कोदयमानानि सन्ति चेत् तेषां ग्रहणं कृत्वा लग्नादीनां साधनं क्रियते तर्हि किं भविष्यति। अर्थात् भास्करेण स्पष्टमेव उक्तं वर्तते यत् यानि क्षेत्राणि प्रतिपादितानि सन्ति तान्येव स्थूलानि सन्ति। कथं? तत्र भास्करेण स्वयमेव उक्तम्। अर्थात् क्षेत्राणां स्थूलत्वात् स्थूला उदया भवन्ति राशीणां सूक्ष्मार्थी होराणां कुर्याद्दिक्काणानां वा। चेत् सूक्ष्म उदयमानस्य जिज्ञासा वर्तते तर्हि द्रेष्काणादेव तस्य संसाधनं कर्तव्यं। तदनन्तरम् अनेनैव प्रकारेण पाठस्य परिपूर्तिः भवति। चेत् पाठस्य सारांशिकायाः यदि इच्छा वर्तते अर्थात् सारांशरूपेण पाठस्यास्य अध्ययनं केन प्रकारेण वयं कर्तुं शक्नुमः तदा प्रतिपाद्यते मया। वस्तुतः आकाशे ग्रहनक्षत्रादीनां मापकं स्थानं क्रांतिवृत्तमेव अस्ति। षष्ट्युत्तरशतत्रयात्मकम् अंशात्मके क्रांतिवृत्ते 27 नक्षत्राणां 12 राशीनां च व्यवस्था वर्तते। तेन माध्यमेन आकाशीय स्थितीनां प्रभावित क्षेत्राणां च विषयज्ञानं कर्तुं शक्यते। एवमत्र कस्यापि राशेः क्रांतिवृत्तखण्डस्य वा उदये जाते यत् समयमानं लगति तदेव उदयमानम् इति उच्यते। यद्यपि समेषां 12 राशीनाम् अंशात्मकं मानं समानम् एव अस्ति तथापि क्षितिजोदयमानं भिन्नं भिन्नं प्रतिपादितम् अस्ति। कालज्ञापकं नाडीमण्डलं लङ्काक्षितिजे लम्बायमानमस्ति तदा तेन तत्र सर्वेषां 12 राशीनां कलात्मकं मानमपि समानमेव भवितुमर्हति। परञ्च मेषादीनां राश्यादि परिमाणपरिचायकस्य क्रांतिवृत्तस्य क्षितिजे तिरश्चीनत्वात् तद्विभागानां कलात्मकभोगाः भिन्नाः भिन्नाः भवन्ति इति तु। गोलीयदृष्ट्या क्रांतिवृत्तस्थरास्यादि रास्यद्यन्तबिन्दौ उपरिगत ध्रुवप्रोतवृत्तयोः अन्तरं नाडीवृत्ते रास्युदयमानं भवति इति तु स्पष्टमेव वर्तते। अनेनैव प्रकारेण पाठस्यास्य समासेन परिपूर्तिः भवति। अतः इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।